कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मनिवा प्रकृते स्वभावात् करोमि यद् सकलं परस्मै नारायणेति समर्पयामि। शरणं व्रजामि क्षमस्व परमेश्वरः। मन्त्रहीनं क्रियाहीनं भक्तिहीनं क्षमस्व परमेश्वरः। फुल टिके समस्त फुल टिके समस्त। विश्वदेवाय शांति ब्रह्म शांति सर्वकर्म शांति शांतिरेव शांति श्यामा शांतिरेधि। ओम शांति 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 सर्वार्थ शांतिर्भवतु।